मनसा परिक्रमा मन्त्रः ॐ प्राचीदिगतिरधिपतिरसितो रक्षितादित्या युषवः तेभ्यो नमो दिपतिभ्यो नमो रक्षितृभ्यो नमः ईशुभ्यो नमयेभ्यो अस्तु यो द्वेष्टियं वयं विस्मस्तं पूजं भेदद्मः ॐ दक्षिणादिगिन्द्रोऽधिपतिस्थिरश्चिराजि रक्षितापितरैषवः तेभ्यो नमो दिपतिभ्यो नमो रक्षितृभ्यो नमः ईशुभ्यो नमयेभ्यो अस्तु यो द्वेष्टियं वयं विस्मस्तं भोजं भेदद्मः ॐ प्रतीचीदिग्वरुणोऽधिपतिः मृणाको रक्षितापितरैषवः तेभ्यो नमो दिपतिभ्यो नमो रक्षितृभ्यो नमः ईशुभ्यो नमयेभ्यो अस्तु यो द्वेष्टियं वयं विस्मस्तं भोजं भेदद्मः ॐ उदीचीदिक्सोमोऽधिपतिस्वजो रक्षितान्नविषवः तेभ्यो नमो दिपतिभ्यो नमो रक्षितृभ्यो नमः ईशुभ्यो नमयेभ्यो अस्तु यो द्वेष्टियं वयं विस्मस्तं भोजं भेदद्मः ॐ ऊर्ध्वादिग्वरुणोऽधिपतिः वीरुधैषवः तेभ्यो नमो दिपतिभ्यो नमो रक्षितृभ्यो नमः ईशुभ्यो नमयेभ्यो अस्तु यो द्वेष्टियं वयं विस्मस्तं भोजं भेदद्मः ॐ ऊर्ध्वादिबृहस्पतिरधिपतिः शुक्रो रक्षिता वर्षविषवः तेभ्यो नमो दिपतिभ्यो नमो रक्षितृभ्यो नमः ईशुभ्यो नमयेभ्यो अस्तु यो द्वेष्टियं वयं विस्मस्तं भोजं भेदद्मः इति मनसा परिक्रमा मन्त्रः।